ओम नमो भगवते वासुदेवाय। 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 शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगविज्ञानगम्यं वन्दे विष्णुभवभयहरं सर्वलोकैकनाथम्। ॐ नमो नारायणाय। ॐ श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः। अर्जुन का विषाद योग से आगे हम सभी दूसरे अध्याय में पढ़ते हैं। ठीक है, आइए। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवान् उवाच कुतस्त्वां कष्मलमिदं विषमेशमुपस्थितम् अनार्यजुष्टमश्वर्वज्ञ अपकीर्तिमकर अर्जुनः। अपकीर्तिकरमर्जुनः क्लैब्यमास्मगमः पार्थं नैतयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठत् परन्तपः। अर्जुन उवाच कथं भीष्ममहं शङ्खे द्रोणं च मधुसूदन ईशुभिः प्रतियोत्स्यामि पूजर्हावरिसूदनः। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तिं भैक्षम्पिह लोके हत्वार्थं कामास्तु गुरुनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपीह लोके हत्वार्थकामास्तु गुरुन्निहैव भुञ्जीव भोगान् रुधिरप्रदिग्धान्। न चैयद्विद्य कतरन्नो गरीयो यद्मा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषाम स्ते अवस्थिता प्रमुखे धृतराष्ट्राः। कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेता यच्चेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्ते अहं शाधि मां त्वां प्रपन्नं न हि प्रपश्यामि ममापन्युद्याद यच्छोकमोक्षोकषडमिन्द्रियाणाम् अवाप्य भूमा वशपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यं। संजय उवाच एवं मुक्त्वा ऋषिकेशं गुडाकेशः परन्तपः न योत्सस्यैति गोविन्द मुक्त्वा तुषडीं बभूवः। तमुवाच ऋषिकेश प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशौच्याननवेशोच्यस्त्वं प्राज्ञावदांश्च भाषसे गतासून गतांसूंश्च ननु शोचन्ति पंडिताः। न त्वेवावहं जातु नाशं न त्वं जिनेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परं देहिनो अस्मिन् यथा देहे कौमारे यौवनं जरा तथा देहान्तप्राप्तिर्धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखवः दुःखदाः आगमपायिनो नित्यास्तांस्त्रितितिक्षस्व भारत। यः निबध्यन्ते पुरुषं पुरुषर्षभः समदुःख सुखं धीरं सोऽमृत्वया कल्पते नाशतो विद्यते भावो नाभावो विद्यते शतः उभयोरपि दृष्टोऽन्तस्त्वनयोरस्तत्त्वदर्शिभिः। अविनाशी तु तद्धि येन सर्वमिदं ततं
विनाश अव्ययस्य न कश्चित् कर्तुम् अर्हति। अन्तवन्तम् इमे देहा नित्यशोक्ता शरीरिणः अनासीनो अप्रमेयस्य तस्माद् युद्धस्व भारतः। यः एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतौ नायं हन्तिं न हन्यते न जायते म्रियते वा कदाचित् नान्यं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं य एनमजव्ययं कथं स पुरुषः पार्थं कं घातयन्ति हन्तिकं वसांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णः नान्यानि शनयाति नवानि देहि नैनं छिन्दन्ति शास्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अक्षेद्यो अयमादयो अयं क्लेद्यो वशोष्य एव च नित्यः सर्वगतस्थाणुरचलोऽयं सनातनः अव्यक्तो अयं चिन्तयोऽयं विकार्यो अयमुच्यते तस्मादेवं विदित्वैनं ननु शोचितुम् अर्हसि। अथ चैनं नित्यजातं नित्यं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। जातस्य हि ध्रुवोर्मृत्युर्ध्रुवं जन्म मृतस्य च तस्मादपरिहारार्थे न त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारतः अव्यक्तनिधनान्येव तत्र का परिवेदना। आश्चर्यवत् पश्यति कश्चिदेनमाश्चर्यवद्वती तथैव चान्या आश्चर्यवश्च नैव मन्य शृणोति श्रुत्यापेन वेद चैव कश्चित्। आश्चर्यवत् पश्यति कश्चिदेनमाश्चर्यवद्वती तथैव चान्यः आश्चर्यवश्चैनमन्यः शृणोति श्रुत्याप्ययेनं वेद वेदं न चैव कश्चिद्। देहि नित्यं वध्योऽयं देहे सर्वस्य भारतः तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। स्वधर्मम् अपि चावेक्ष्य न विकम्पितुमर्हसि। धर्माद्धियुद्धाच्छेयो अन्यक्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारम् अपावृतं सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमीदृशम्। अथ चेत्त्वैमं धर्म्य संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां सम्भावितस्य चाकीर्तिं मरणादतिरिच्यते। भयाद्रणादुत्परं मन्स्यन्ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम्। अवाच्यवादांश्च बहूनि वदिष्यन्ति तवाहिताः निन्दन्ति तस्तव सामर्थ्यं ततो दुःखतरं ननु किम्। हतो वा प्राप्स्यसि स्वर्गं जित्वं वा भोक्ष्यसे महीं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः। सुखदुःखसमे कृत्वा लाभालाभौ जयाजयौ सुखदुःखसमे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि। एषा अभिहिता संख्ये बुद्धियोगेऽर्तिमां शृणु। बुद्ध्या युक्तो यया पार्थं कर्मबन्धं प्रहास्यसि नेहाभिक्रमणाशोऽस्त्यसंशयो
अस्ति प्रत्यवायो न विद्यते स्वल्पम् अस्य हि धर्मस्य त्रायते महतो भयात्। व्यवसायित्मिका बुद्धिरेकेह कुरु नन्दनं बहुशाखा हनन्ताश्च बुद्धयो व्यवसायिनः य इमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः वेदवादरता पार्थं नान्यस्तदस्तीति वादिनः कामात्मनः स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रतिं भोगैश्वर्यप्रसक्तानां तया परितचेतसां व्यवसायित्मिका बुद्धिः समाधौ न विधीयते। त्रैगुण्यविषया वेदास्त्रैगुण्यो भवार्जुनः निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षमात्मवान्। यवनार्थम उदप्याने पाने सर्वतः समलुप्तोदके तान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्थे मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते सङ्गोऽस्त्वकर्मणि योगस्तु कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जयः सिद्धसिद्धयो शमो भूत्वा समत्वं योग उच्यते। दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जयः बुद्धौ शरणं विविच्छिन्न कृपणा फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ता पदं गच्छन्तनायमयम्। यदा ते मोहकलिलं बुद्धिर्व्यतिरिष्यति तदा गन्तासि निर्वेदं श्रोतव्ययस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगमवाप्स्यसि। स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितधि किं प्रभाषेत किमाशीत व्रजेत किं प्रजाहाति यदा कामान् सर्वान् पार्थं मनोगतान् आत्मामन्यवेवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते। दुःखेष्वनुद्विग्नमना सुखेषु विगतस्पृह वीतरागभयक्रोध स्थितधीर्मुनिरुच्यते। यः सर्वत्र नभिस्नेह तत्प्राप्य शुभाशुभं न विदन्ति न द्वेष्टा तस्य प्रज्ञा प्रतिष्ठिता नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता अचिन्त्य व्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार हेतवे ब्रह्मणे नमः। यदा संरते चायं कुर्मो अङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिताः विषयाः विनिवर्तन्ते निराहारस्य देहिनः रजवर्जमरसोऽप्यस्य परं दृष्ट्वा निवर्तते। यततो ह्यापि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्तया शीतमत्परः वशे हि यस्येन्द्रियाणि तस्य प्राज्ञा प्रतिष्ठिता
ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः क्रोधाति भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशाद् बुद्धिनाशो बुद्धिनाशः प्रणश्यति रागद्वेषवियुक्तैस्तु विषया इन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादाम् अधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रशानचेतसो ह्याशु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिर्युक्तस्य न च युक्तस्य भावना न चाभावतः शान्तिर्शान्तस्य कुतः सुखम् इन्द्रियाणि हि चरतां यन्मनो अनुविधीयते तदस्य हरतिं प्राज्ञां वायुर्नामिवाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिताः या निशा सर्वभूतानां तस्यां जागर्ति संयमे यस्यां जागर्ति भूतानि सा निशा पश्यतो मुनेः अपूर्यमाणामचलं प्रतिष्ठ समुद्रमापः प्रविशन्ति यद्वत् तद्वत्त्वकामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान् सर्वान् पुमाश्चरितं निष्प्रियः निर्ममं निरहङ्कार स शान्तिम् अधिगच्छति एषा ब्राह्मी स्थितः पार्थं नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति। ॐ तत्सद इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यानां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। हरिः ओम तत्सत् हरिः ओम तत्सत् हरिः ओम तत्सत्। आप सभी के मध्य मैं श्रीमद् भगवत गीता का दूसरा अध्याय सांख्य योग नामक दूसरा अध्याय लेकर के उपस्थित हुआ था। आप सभी भी अपने इस जीवन में द्वितीय अध्याय सुन करके आनंद का अनुभव करेंगे। इस प्रयास के साथ द्वितीय अध्याय संपूर्ण हुआ। पुनः मिलेंगे आप सभी को तीसरे अध्याय में। नमस्कार।